काकः काव् काव्। अन्या चटकः आसीत्। चटका चिउ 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 इति शब्दः आपयति। काकस्य गृहं गोमयस्य, चटकायाः गृहं मोमस्य। एकस्मिन् दिने अत्यधिका वृष्टिः रात्रिपर्यन्तम् अभवत्। काकस्य गृहं वृष्टौ नष्टम् अभवत्। काकः चटकायाः गृहम् अगच्छत्। अवदत्, हे चटके, किम् अहं तव गृहे प्रविशामि? चटकः अवदत्, नहि नहि काकभ्राता, अहं मम शिशुं स्नापयामि। किञ्चित् समयानन्तरम् आगच्छत्। काकः पुनः किञ्चित् समयानन्तरम् आगच्छत्। अवदत्, हे चटके, किम् अधुना अहं तव गृहे प्रविशामि? चटकः अचिन्तयत्। अवदत्, नहि रे काकभ्राता, अहं मम शिशुं दुग्धं पाययामि। काकः पुनः तत्र आगच्छत्। अवदत्, हे चटके, किम् अधुना अहम् अन्तः प्रविशामि? चटकः अवदत्, नहि नहि काकभ्राता, अधुना मम शिशुः स्वपिति। किञ्चित् समयानन्तरम् आगच्छत्। काकः चतुर्थं वारं तत्र आगच्छामि। अवदत्, चतुर्थं वारं तत्र आगच्छामि। सः गृहात् स्वादिष्टभोजनस्य गन्धं जिघ्राति। अन्तः प्राविशत्। तत्र महानसे भोजनपात्रात् भोजनं कर्तुम् आरब्धवान्। तस्य पुच्छः अग्निदग्नः अभवत्। अग्नेः तापात् भीतः काकः तत्र बहिः गत्वा शीघ्रम् आरब्धवान्। गच्छन् सः आक्रन्दवान्, चटकायाः भोजनं काव्, यदासीत् मुखे मम काव्, पुच्छो अभवत् अग्निदग्नः काव्, परपीडनस्य फलं काव् काव्।